योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, शास्त्रप्रणयिनः, विद्याव्यासङ्गिनः, श्रवणभक्तिनिष्ठाः भवन्तः सर्वेपि रसिकाः भावुकाः सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन भगवत्पादानां श्रीमच्छङ्कराचार्याणाम् अनुकम्पया विभोर्वात्सल्येन च अद्य पुनरेकवारं फाल्गुनमासे शुक्लपक्षे एकादश्यां सोमवासरे एतदनुसारं मार्चमासस्य 10मे दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपूर्वकं विवेकचूडामणिरिति ग्रन्थस्य आश्रयं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः श्रीमच्छङ्कराचार्याः अत्र तत्त्वमसीति महावाक्यस्य जहल्लक्षणया अजहल्लक्षणया च बोधं कारयन्ति। सदेवदत्तोऽयमितीह चैकता विरुद्धधर्मांशमपास्य कथ्यते यथा तथा तत्त्वमसीति वाक्ये विरुद्धधर्मानुभयत्र हित्वा संलक्ष्य चिन्मात्रतया सदात्मनोरखण्डभावः परिचीयते बुधैः। एवं महावाक्यशतेन कथ्यते ब्रह्मात्मनोरैक्यमखण्डभावः। एतयोः द्वयोः श्लोकयोः चर्चा चलति। अत्र च श्रीमद्भगवत्पादाः कथयन्ति यत् किं तात्पर्यं तर्हि अत्र देवदत्तशब्दः अस्माभिः विलोकितः। बहुधा शास्त्रेषु अनेन नाम्ना बहवः वाक्यप्रयोगाः कृताः सन्ति। तदेकं पद्यम् अस्माभिः विलोकितं। यथा सः अयं देवदत्तः, कोऽयं देवदत्तः, सः अयं देवदत्तः, अयं सः देवदत्तः अस्ति यस्य अस्माभिः पूर्वं चर्चा कृता वर्तते। सः अयं देवदत्तः अस्ति यस्य चर्चा शास्त्रेषु विविधवाक्येषु समये समये कृता वर्तते। तर्हि एवं प्रकारेण सः एवं अयम् इति सर्वनामशब्दयोः प्रयोगः
अत्र कृतः वर्तते। तात्पर्यार्थस्य ज्ञानं न भवति चेदेव अत्र विशेषतः चर्चायाः आवश्यकता भवति, नान्यथा स्वतः बोधः भवति यदत्र कथनस्य किं तात्पर्यं। सर्वनाम शब्दस्य केन प्रकारेण अत्र द्विधा प्रयोगः कृतः अस्ति तस्मिन् सन्दर्भे एव अत्र अस्माभिः इदं ज्ञेयमस्ति यद् मनुष्यः जन्म प्राप्नोति, ईश्वरः अजन्मा अस्ति। एतयोः द्वयोः इदमेकं वैशिष्ट्यं वर्तते। मनुष्यः जन्म प्राप्नोति एवं च ईश्वरः अजन्मा अस्ति। मनुष्यः तादृशः अस्ति यस्य काचित् मर्यादा वर्तते, किन्तु ईश्वरः अमर्यादितः अस्ति। तद्वत् मनुष्यस्य विनाशः भवति, अतः मनुष्यः विनाशशीलः अस्ति, ईश्वरः अविनाशी अस्ति। मनुष्यः मृत्युधर्मेण युक्तः अस्ति, परमात्मा मृत्युंजयः अस्ति, ईश्वरः मृत्युंजयः अस्ति, अतः अजरामरः वर्तते। एते सर्वेपि गुणाः, एतानि विशेषणानि यदि अस्माभिः सम्यक् प्रकारेण विचार्यन्ते चेत् यद् अन्ते अवशिष्यते तत् चैतन्यम् इति एकं शुद्धं चैतन्यमस्ति इति अत्र कथनस्य तात्पर्यं वर्तते। कः जीवः कः शिवः, कः जीवात्मा कः परमात्मा, द्वयोः अपि यदि तुलना कर्तव्या अस्ति तो जीवात्मनि के गुणाः सन्ति, कानि विशेषणानि सन्ति, कः परमात्मा, किं च तस्य वैशिष्ट्यं, के गुणाः, कानि विशेषणानि। तर्हि यथा अस्माभिः इदं ज्ञातम्, अत्र तु बहु समासभाषया संक्षेपेण तानि विशेषणानि प्रदत्तानि सन्ति, गुणाश्च निगदिताः सन्ति। जीवात्मनः काचिदेका सीमा भवति, विचारस्य, सामर्थ्यस्य, जीवनस्य, आयुकर्मणोः, किन्तु परमात्मा असीमितः अस्ति, तस्य सीमा नास्ति, एवं च सः विपुलः व्याप्तः सर्वत्र सर्वदा सर्वेषु विराजमानः अस्ति। जीवात्मनः सत्ता त्रिषु कालेषु नास्ति, परमात्मनः सत्ता त्रिषु कालेषु वर्तते। जीवात्मा एकस्मिन् समये एकस्मिन् स्थाने एव भवति, परमात्मा एकस्मिन् समये सर्वेषु स्थानेषु भवति। तद्वत् जीवात्मा मायया आवृतः भवति, परमात्मा मायारहितः अस्ति, मायातीतः अस्ति। अर्थात जीवात्मा मायाधीनः, परमात्मा मायाधीशः। एवं प्रकारेण एतयोर्द्वयोर्मध्ये गुणदृष्ट्यापि बहु वैलक्षण्यं वर्तते। तर्हि शास्त्राणि श्रुत्वा श्रुत्वा पठित्वा पठित्वा जीवात्म परमात्मनोः भेदः कः एतयोर्द्वयोर्मध्ये, तर्हि तेन प्रकारेण ज्ञातुं शक्यते यद् जीवात्मा परमात्माधीनः अस्ति, परमात्मा जीवात्माधीनः नास्ति। जीवात्मनः आधारः परमात्मा अस्ति, परमात्मनः आधारः जीवात्मा नास्ति। जीवात्मनः अस्तित्वं तदा अस्ति यदा जीवात्मा शरीरं धृत्वा तिष्ठति। परमात्मा तथा नास्ति, परमात्मनः स्वरूपं तादृशं नास्ति यत् सदा सर्वदा तेन शरीरं धृत्वैव पृथिव्याम् आगन्तव्यमेव भवति इति। विना शरीरमपि सः स्थातुं शक्नोति। जीवात्मा यदि विना शरीरं तिष्ठति
चेदन्ये जीवाः भयान्विताः भवन्ति। एवं प्रकारेण अत्र एतदेव लक्षितं भवति यत् सहस्राधिकमहावाक्यानि सन्ति, वेदवचनानि सन्ति, किन्तु तेषु वेदवचनेषु यः जीवः अस्ति तस्य परमात्मनि ऐक्यम् अस्ति। एतादृशम् अर्थं प्रतिपादयति न केवलम् एकं वाक्यम्, अपि तु बहूनि वेदवचनानि, बहूनि वेदवाक्यानि तथाविधानि सन्ति यत्र द्वयोः ऐक्यं प्रतिपादितं वर्तते इति कृत्वा भगवत्पादाः श्रीमत् शंकराचार्याः कथयन्ति जीवो ब्रह्मैव नापरः। तस्मिन् सन्दर्भे इयं चर्चा चलति। यः विद्वान् भवति, यः पंडितः भवति, यः शास्त्रज्ञः भवति, सः जानाति। किं जानाति? यद् एतयोर्द्वयोर्मध्ये साम्यं किम्, वैषम्यं किमिति ज्ञेयं नास्ति, साम्यं किमिति ज्ञेयं वर्तते। सारभूतं तत्त्वं किम्, ईश्वरस्य यत् स्वरूपं वर्तते, मनुष्यस्य यद् स्वरूपम् अस्ति, तयोर्द्वयोर्मध्ये साररूपम् ऐक्यं, सारभूतम् एकं तत्त्वं किम् अस्ति? तर्हि यद् ईश्वरस्य स्वरूपं तदेव मनुष्यस्यापि स्वरूपं वर्तते। अतः स्वस्वरूपानुसन्धानं कर्तव्यमस्ति इति। स्वरूप विस्मृतिः इति अज्ञानं, स्वस्वरूपानुसन्धानम् इति ज्ञानम्। यथा भगवत्पादाः आचार्यचरणाः श्रीमद्वल्लभाचार्याः कथयन्ति। किं कथयन्ति? तर्हि पञ्च अध्यासाः सन्ति इति कथयन्ति। देहाध्यासः, इन्द्रियाध्यासः, प्राणाध्यासः, अंतःकरणाध्यासः एवं च स्वरूप विस्मृतिः। तर्हि एवं प्रकारेण अध्यास शब्दस्य अर्थः भवति मिथ्याज्ञानम्। मिथ्याज्ञानम्। तर्हि देहाध्यासः अर्थात् किं मिथ्याज्ञानम्? तर्हि अयं मम देहः एव मम आत्मा अस्ति, वा देहः अर्थात् आत्मा, अर्थात देह बुद्धि, देहः एव सर्वोपरि अस्ति। एतादृशः व्यवहारः, एतादृशः विचारः, एतादृशं कथनम् इति देहाध्यासः। इन्द्रियाध्यासः, तत्र इन्द्रियाणाम् एव प्राधान्यं वर्तते। शरीरेषु यदि कस्यचित् सर्वाधिकं महत्त्वम् अस्ति चेत् तद् महत्त्वं वर्तते इन्द्रियाणाम्। एतादृशं विचारयति यः स इन्द्रियाध्यासः। पश्चादस्ति प्राणाध्यासः, अर्थात् शरीरे पंच प्राणाः, पंच उपप्राणाः आहत्य 10 प्राणाः सन्ति। तेषां 10 प्राणानाम् एव सर्वाधिकं महत्त्वं वर्तते। एतादृशं चिन्तनं यस्य अस्ति तत्र प्राणाध्यासः। पुनः कश्चित् विचारयति अंतःकरणाध्यासः, अर्थात् मनः, बुद्धिः, चित्तम्, अहंकारः। एतत् चतुष्टयं महत्वपूर्णम् अस्ति। एतान् विना वा एतैर्विना, विना इति अव्यय प्रयोगे द्वितीयापि भवति, तृतीयापि भवति। तर्हि एतान् विना एवं च एतैर्विना, एतैर्विना नाम मनः, बुद्धिः, चित्तम्, अहंकारः। एतैर्विना स्थातुं न शक्यते। एतैर्विना शरीरस्य कश्चिदपि व्यवहारः न भवति। एतादृशं यदि कश्चित् चिन्तयति चेत् अंतःकरणाध्यासः। एवं च अन्ते उक्तं स्वरूप विस्मृतिः। स्वरूप विस्मृतिः
अर्थात स्वस्य बोधः नास्ति, कोऽहम् इत्यस्य ज्ञानं नास्ति इति स्वरूपविस्मृतिः। तर्हि मनुष्यस्य परमं चरमं लक्ष्यं किम्? तस्मिन् सन्दर्भे शास्त्रं कथयति स्वस्वरूपानुसन्धानम्। अहं कः, कोऽहम् इत्यस्य बोधः एव मनुष्यस्य परमं चरमं लक्ष्यमस्ति। कदाचित् विवेकचूडामणिरिति ग्रन्थेन तद् ज्ञातुं शक्यते, कदाचित् अष्टावक्रगीतया तद् ज्ञातुं शक्यते, कदाचित् भगवद्गीतया तद् ज्ञातुं शक्यते, कदाचित् ईशोपनिषदा तद् ज्ञातुं शक्यते, कदाचित् तैत्तरीयोपनिषदा तद् ज्ञातुं शक्यते। एवं प्रकारेण बहवः मार्गाः निर्दिष्टाः सन्ति। केनचित् एकेन मार्गेण वक्तुं न शक्यते यद् आत्मनः स्वरूपम् अत्र अनेन ग्रन्थेनैव ज्ञातुं शक्यते। अध्यात्मपरम्परायां, भारतीयपरम्परायां वेदैर्युतानि शास्त्राणि यानि सन्ति तानि सर्वाण्यपि स्वस्वरूपानुसन्धानाय एव सन्ति, आत्मबोधाय एव वर्तते इति कृत्वा आत्मबोधः इति भगवत्पादानां महत्त्वपूर्णः एकः ग्रन्थः अस्ति। तद्वत् तत्त्वबोधः इति परमात्मनः भगवत्पादानां श्रीमच्छङ्कराचार्याणाम् एकः महत्त्वपूर्णः ग्रन्थः वर्तते। अतः प्राप्ते अवसरे आत्मबोधः तत्त्वबोधः इत्यनयोः द्वयोः ग्रन्थयोः अपि अभ्यासः कर्तव्यः। तर्हि अत्र उक्तं स्वस्वरूपानुसन्धानं, मम लक्ष्यमस्ति तत्, मम कार्यमस्ति तत्, यथा कथमपि मया तद् ज्ञेयं वर्तते इति अत्र। तर्हि एतयोर्द्वयोर्मध्ये, एतयोः द्वयोः स्वरूपविषये विप्रतिपत्तिः नास्ति, भेदः नास्ति, भिन्नता नास्ति, अभिन्नत्वं वर्तते इति कृत्वा भगवत्पादाः कथयन्ति जीवो ब्रह्मैव नापरः इति कृत्वा परमात्मा कथयति ममैवांशो जीवलोके। तर्हि एतस्य वाक्यस्य उच्चारणं न, अपितु अनुभवः कर्तव्यः, पश्चात् अनुभूतिः कर्तव्या। दिवसे यदापि अवसरः लभ्यते चेत् एकवारम् एतस्यैव मन्त्रस्य जपः कर्तव्यः। यदहं परमात्मनः अंशः अस्मि, अहं परमात्मनः अंशः अस्मि। कारणं सः स्वयं परमात्मा वदति ममैवांशो जीवलोके, त्वं मम अंशः असि, त्वं मम अंशः असि इति भगवद्गीतायां भगवान् कथयति चेत् अस्माभिरपि वक्तव्यम्, अहं भवताम् अंशः अस्मि, अहं भवताम् अंशः अस्मि इति अस्माभिः वक्तव्यं। सः कथयति त्वं मम अंशः असि। तर्हि एवं प्रकारेण द्वयोः ऐक्यं तदानीमेव ज्ञातुं शक्यते। यथा अहं तव अस्मि तद्वत् त्वं मम असि इति पूर्णं वाक्यं भवति। एकं वाक्यम् उच्यते चेत् अर्धं वाक्यम् अस्ति। ईश्वरः कथयति त्वं मम, त्वं मम, त्वं मम, किन्तु अस्माभिः न उच्यते अहं तव। कश्चित् दूरध्वनिं करोति किन्तु अस्माभिः दूरध्वनिं नोत्थाप्यते चेत् वार्ता न भवति। एवं प्रकारेण द्वयोः पक्षयोः ऐक्यम् अत्र आवश्यकं वर्तते। सः कथयति त्वं मम, त्वं मम, त्वं मम, तद्वद् अस्माभिरपि वक्तव्यमस्ति अहं तव, अहं तव, अहं तव। वयं किं वदामः? तवास्मि। वाल्मीकिरामायणे अपि युद्धकाण्डे 18 अध्याये 33तमः श्लोकः वर्तते। सकृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यो ददाम्य तद्व्रतं मम। भगवान् रामः स्वयं वदति। कश्चिदागत्य एकवारमपि यदि वदति अहं तवास्मि एवं च शरणागतिं प्राप्नोति चेत् सकृदेव प्रपन्नाय एकवारमेव शरणागतिः कर्तव्या भवति। यदि जीवात्मा शरणागतिं स्वीकरोति तवास्मीति च याचते, न केवलम् आगत्य तिष्ठति अपितु एकं वाक्यं वदति अहं तवास्मि। अर्थात् मन्दिरं गन्तव्यम् इति प्रथमं सोपानं, किन्तु गत्वापि भगवता सह वार्तालापः कर्तव्यः इति द्वितीयं सोपानं। भगवान् श्रीरामः एतस्मिन् श्लोके तत् कथयति। सकृदेव प्रपन्नाय, एकवारमेव आगच्छतु किन्तु आगत्य एकं वाक्यं वदतु अथवा एकं शब्दं वदतु। कः शब्दः? सः तवास्मि, भवदीयोऽस्मि, भवतामस्मि।
तर्हि भगवान् श्रीरामः कथयति सकृदेव प्रपन्नाय तवास्मीति च याचते अभयं सर्वभूतेभ्यो सर्वभूतेभ्यः अभयं ददामि ददामि एतद् व्रतं मम इदं मम व्रतम् अस्ति अहं वचनं ददामि तदहं व्रतं परिपालयामि। भगवान् श्रीरामस्तु रघुवंशीयः अस्ति सूर्यवंशे समुत्पन्नः तर्हि एकवारं वचनं ददाति चेत् पूर्णरीत्या सः परिपालयति। रामचरितमानसस्य अयं सिद्धान्तः वर्तते रघुकुलरीत सदा चली आई प्राण जाय पर वचन न जाय। भगवता श्री रामचंद्रस्य इदं वचनं रामचरितमानसे वचनं संस्कृते वचनम् अर्थात वचनं नाम यद् व्रतम् अस्ति तद् व्रतं परिपालनीयं। यथा भगवता रामेण उक्तम् अहम् एकपत्नी व्रतधरः अस्मि भवतु मम पित्रा त्रयः विवाहाः कृताः किन्तु मया एकः एव विवाहः कर्तव्यः अस्ति इति तद्वचनमासीत् तद्व्रतमासीत् चेत् तद्व्रतं तद्वचनं यथा रामेण परिपालितं तद्वत् अत्रापि भगवान् श्रीरामः यथा कथयति तद्वदत्र ईश्वरस्य इदं वचनं वर्तते यद् भवतु वेदेषु विविधानि वाक्यानि सन्ति किन्तु तेषु सर्वेषु वाक्येषु एकं वाक्यं तादृशं वर्तते यत् सहस्राधिकवाक्येषु अयं भावः अस्ति। सः भावः कः? जीवात्म परमात्मनोः ऐक्यम्। एतस्मिन् सन्दर्भे बहूनि वाक्यानि सन्ति ब्रह्म विषये आत्मा विषये वा आत्म विषये ब्रह्मात्मैक्य विषये बहूनि वाक्यानि सन्ति। किमर्थं बहूनि वाक्यानि सन्ति? कारणम् ईश्वरः भारं दत्त्वा इदं कथयति यद् आवयोर्द्वयोर्मध्ये भेदः नास्ति यूयं यूयं वयं वयम् इति न। युष्माकं बदरी चक्रम अस्माकं बदरी तरुः बादरायण संबंधात् यूयं यूयं वयं वयम् एतादृशः भावः न अपितु आवयोर्मध्ये भेदः नास्ति। अत्र भगवत्पादाः अनेन श्लोकेन तदेव कथयन्ति यत् जीवात्म परमात्मनोः ऐक्यं वर्तते कारणं वेदेषु बहूनि वचनानि सन्ति। यदि एकवारम् उक्तमस्ति चेत् कदाचित् तत्र विप्रतिपत्तिः भवति संशयः भवति यदि एकवारमेव कथितं वर्तते। यदि कश्चित् मनुष्यः वारं वारं कथयति इत्यस्य अर्थः तादृशः भवति सः एवमेव न कथयति रुदा कथयति मुदा कथयति भावेन कथयति श्रद्धया कथयति। तद्वत् वेदवचनेषु इदमेकं वचनं बहुधा आगच्छति बहुवारं प्रोक्तमस्ति जीवात्म परमात्मनो ऐक्य विषये अर्थात् तद्वचनं महत्वपूर्णमस्ति। परमात्मना स्वतः इदम् उक्तं वर्तते स्वेन स्वीकारितमस्ति। पश्चात् तु तत्र संशयः न कर्तव्यः भवति किन्तु एतस्य वाक्यस्य अनुभूतिः तदा भवति एतस्य वाक्यस्य अर्थबोधः तदा भवति यदा देहं विहाय देहात् उपरि किमपि अस्ति इति विचिन्त्य व्यवहरणीयं भवति। अर्थात् देहबुद्ध्या एव विचारः न कर्तव्यः। तस्मात् उपरि यदि मनुष्यः विचारयति चेत् जगतः बोधः भवति। अस्माभिः देहदृष्ट्या विचार्यते। हनुमान् कथयति देहबुद्ध्या तु दासोऽस्मि इति प्रथमं सोपानं जीवबुद्ध्या त्वदंशकः इति द्वितीयं सोपानम् आत्मबुद्ध्या त्वमेवाहम् आत्मबुद्धिः इति तृतीयं सोपानं न अन्तिमं सोपानं चरमं सोपानं परमं सोपानं। तया दृष्ट्या विचारः कर्तव्यः वर्तते। यथा अस्मासु मनः भवति तादृशम् एव मनः परमात्मनि न भवति। यथा अस्माकं बुद्धिः तादृशीरेव परमात्मना बुद्धिः इति न। ततोपरि वर्तते ततोपरि अस्ति।
तर्हि देहबुद्ध्या एव विचारः न कर्तव्यः चेद् वस्तुजगतः बोधः भवति। मनः इत्यस्मिन् सन्दर्भे अपि विचारः न कर्तव्यः। कारणं भवतु परमात्मना उक्तम् इन्द्रियाणां मनश्चास्मि, किन्तु शास्त्राणि तदपि कथयन्ति यद् ईश्वरे मनः न भवति। कुत्रचित् तु शास्त्रे तथा लिखितं वर्तते यद् देवर्षि नारदः भगवतः मनः अस्ति। यथा मनः सर्वत्र चलति तद्वद् नारदः सर्वत्र आवागमनं करोति, आगच्छति, गच्छति, भ्रमति, अटति। किमर्थं नारदः एतावत् भ्रमति? कारणं भगवतः मनः एवं च मनसः स्वभावः अस्ति यद् परिभ्रमणं कर्तव्यम्, एकस्मिन् स्थाने न स्थातव्यम्। किन्तु मनः अपि परमं चरमं लक्ष्यं नास्ति, तया दृष्ट्यापि अस्माभिः विचारः न कर्तव्यः अस्ति। ततोपरि किमपि वर्तते इति धिया पश्चात् बुद्धिः आगच्छति। बुद्धिः अपि विक्षेपं जनयति, बुद्धिः भेदं जनयति। बुद्ध्याः कार्यं किमस्ति? सः भेदं जनयति, अर्थात् भेदबुद्धिः। भेदबुद्धिः अर्थात् इदं सुखम् इदं दुःखम्। व्यवसायात्मिका बुद्धिरेकेह कुरुनन्दन। तद्वत् अत्र बुद्ध्याः कार्यं किं? सः भेदं जनयति। मामकाः पाण्डवाश्चैव किमकुर्वत संजय। हे संजय, मामकाः किं कुर्वन्ति, पाण्डवाः किं कुर्वन्ति? तर्हि एवं प्रकारेण धृतराष्ट्रः स्वबुद्ध्या भेदं जनयति। एते मामकाः नाम मम पुत्राः, एते पाण्डवाः नाम पाण्डुपुत्राः। तथा न विचारयति यदेते सर्वेपि मदीयाः, इदानीं पाण्डुः नास्ति इति कृत्वा पाण्डवाः अपि मत्पुत्राः एव सन्ति। तथा न विचारयति। कः न विचारयति? धृतराष्ट्रः। धृतराष्ट्रः एव न, किन्तु धृतराष्ट्रस्य भेदबुद्धिः। अर्थात् बुद्ध्याः कार्यं वर्तते भेदः कर्तव्यः। तर्हि भेदं त्यक्त्वा उपरिष्टात् किमपि विचार्यते यत् बुद्धिः अपि सर्वोपरि नास्ति, तस्य उपरि कश्चिदस्ति। इन्द्रियाणि पराण्याहुः, इन्द्रियेभ्यः परं मनः, मनसस्तु परा बुद्धिः, यो बुद्धे परतस्तु सः। एवं प्रकारेण यदि स्पष्टं कर्तव्यमस्ति, उत्कृष्टं चिन्तनं कर्तव्यमस्ति चेत् मनसा अपि विचारः न कर्तव्यः, बुद्ध्या अपि विचारः न कर्तव्यः, आत्मना चिन्तनं कर्तव्यं। कारणम् आत्मा विचारं न करोति, आत्मा चिन्तनं करोति इति कृत्वा शास्त्रे बहुधा अयं शब्दः प्रयुक्तः वर्तते। आत्मचिन्तनम्, आत्ममन्थनम्, एतादृशाः शब्दप्रयोगाः कृताः सन्ति। आत्मविचारः, एतादृशः शब्दः उचितः न लगति। कारणं किं? तर्हि अत्र इदम् एकमेव कारणं यद् परमात्मा स्वयं जानाति यद् इदम् एकं तादृशं सोपानमस्ति, तत्र सोपानेषु विविधानि सोपानानि सन्ति। तत्र एकं सोपानम् इन्द्रियस्य भवति, एकं सोपानं मनसः भवति, एकं सोपानं बुद्ध्याः भवति, किन्तु ततोपरि चतुर्थं सोपानं महत्त्वपूर्णं वर्तते। यथा एकं सोपानं धर्मस्य भवति, एकं सोपानम् अर्थस्य भवति, एकं सोपानं कामस्य भवति चेत् परमं चरमं सोपानमस्ति मोक्षस्य। तर्हि शास्त्रेषु एवं प्रकारेण एकं सोपानं यमस्य भवति, एकं सोपानं नियमस्य भवति, एकं सोपानम् आसनस्य भवति, एकं सोपानं प्राणायामस्य, प्रत्याहारस्य। एवं प्रकारेण सोपानानि सन्ति चेत् परमं चरमं सोपानमस्ति समाधिः। तद् ईश्वरेण यत्र यत्र सोपानानि प्रदत्तानि सन्ति तत्र परमं चरमं सोपानं किमस्ति तस्य विचारः कर्तव्यः। एकस्मिन्नेव सोपाने अधिककालं यावत् न स्थातव्यम्। अस्माभिः मन्दिरं गम्यते चेत् सोपानात् सोपानं गच्छामः, सोपानात् सोपानं, सर्वाण्यपि सोपानानि आरुह्य अन्ततो गत्वा अस्माभिः गर्भगृहे यथा ईश्वरः तिष्ठति तस्य ईश्वरस्य दर्शनं कर्तव्यमस्ति। तद्वद् अस्माकं जीवने अपि कानिचित् सोपानानि सन्ति।
किन्तु तत्र परमं चरमं सोपानं किमस्ति? मोक्षेच्छा। विविधानाम् इच्छानाम् अपि सोपानानि भवन्ति, किन्तु तेषु तासु सर्वासु इच्छासु परमं चरमं सोपानं किम्? परमं चरमं सोपानमस्ति मुमुक्षुत्वम्। दुर्लभं त्रयमेवैतत् दैवानुग्रह हेतुकं मनुष्यत्वं मुमुक्षुत्वं महापुरुष संश्रयः। यावत् कालपर्यन्तं कस्यचित् महापुरुषस्य संश्रयः न भवति तावत् कालपर्यन्तं मोक्षे धीः, मोक्षबुद्धिः, मोक्षे विचारः, मोक्षेच्छा न भवति। मोक्षे इच्छा इति उच्यते, अन्तिमा इच्छा, सा इच्छा कर्तव्या अस्ति, तस्य महत्त्वं वर्तते, तस्याः इच्छायाः महत्त्वम् अस्ति। तर्हि मुमुर्षुः एवं च मुमुक्षुः इति द्वौ शब्दौ स्तः। एकः शब्दः अस्ति मुमुर्षुः, मृत्योः इच्छा मुमुर्षुः, मोक्षस्य इच्छा मुमुक्षुः। तर्हि पुनरेकवारम्, इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः। एकः समयः भवति, एकः कालः भवति यत्र अस्माकं विचारः भवति इन्द्रियेषु। द्वितीयः कालः तादृशः आगच्छति, तस्मिन् समये अस्माकं विचारः चलति मनविषये। मनो हि द्विविधं प्रोक्तं, शुद्धं च अशुद्धमेव च, अशुद्धं कामसहितं शुद्धं कामविवर्जितं। तर्हि मनसः अपि एका मर्यादा वर्तते, इन्द्रियाणामपि एका मर्यादा अस्ति, तद्वद् एका बुद्धिः वर्तते, बुद्ध्याः अपि एका मर्यादा अस्ति। वृद्धावस्था भवति चेत् पुनः बुद्धिः अपि सहकारं न ददाति, समये समये अस्माभिः सर्वं विस्मर्यते। किम् उक्तवान्, अहं कुत्र अस्मि, मम कोऽस्ति, एतत् सर्वं स्मरणे न तिष्ठति, शनैः शनैः विस्मरणं भवति। तर्हि बुद्धिः अपि शिथिला भवति इति कृत्वा श्रीमद्भागवत महापुराणे प्रथमस्कन्धे 9मे अध्याये देवव्रतः आचार्य भीष्मः वदति, इति मतिरुपकल्पिता वितृष्णा भगवति सात्वत पुंगवे विभुम्नि स्वसुखमुपगते क्वचिद्विहरतुं प्रकृतिमुपेयुषि यद्भव प्रवाह। निजेच्छया भवसुख प्रवाहः, स्वयं परमात्मा संसारं प्रविशति तस्य इच्छया, न कश्चित् प्रेरयति न कश्चित् आदिशति, स्वयं आगच्छति। किन्तु तस्मिन् परमात्मनि मम इयं बुद्धिः स्थिरा भवतु इति मतिरूपकल्पिता वितृष्णा। बुद्धि किन्तु कीदृशी बुद्धि, तत्र विशेषणं प्रदत्तं, वितृष्णा, विगता तृष्णा, इच्छारहिता बुद्धिः। किन्तु ततोपरि एकं सोपानम् अस्ति, एकं सोपानम् इन्द्रियाणां, द्वितीयं सोपानं मनसः, तृतीयं सोपानं बुद्ध्याः, चतुर्थं सोपानम् अस्ति मनसस्तु परा बुद्धिः, यो बुद्धे परतस्तु सः। यस्मिन् सन्दर्भे यस्मिन् विषये अन्तिम परमे चरमे सोपाने केवलम् आत्मनः विचारः भवति। भवतु प्रारम्भदशायां कदाचित् न भवति, किन्तु अस्माकं लक्ष्यं तदस्ति, तत्तु साधनीयं भवति, तत्तु नेत्रयोः पुरस्तात् स्थापनीयं भवति। यद् मम लक्ष्यं तदस्ति, अद्य तस्मिन् विषये मम अधिका गतिः नास्ति, यद् आत्मतत्त्वविषये चिन्तनं कर्तव्यं चेत्, आत्ममन्थनं कर्तव्यं चेत्, भवतु इदानीं तस्मिन् विषये ज्ञानं नास्ति, किन्तु श्रुत्वा श्रुत्वा अभ्यासेन, ज्ञानेन, श्रवणेन, महापुरुषाणाम् आश्रयेण एकवारं तु सा दशा आगमिष्यति, यस्याः दशायाः अस्माभिः प्रतीक्षा क्रियते। अतः शास्त्राणि कथयन्ति, विविधाः इच्छाः सन्ति, किन्तु तासु सर्वासु इच्छासु उत्कृष्टा इच्छा का वर्तते, मोक्षेच्छा। भवतु मोक्षः अपि एका इच्छा अस्ति, किन्तु उत्तमा इच्छा अस्ति। कारणं सर्वासामपि इच्छानां तत्र परिसमाप्तिः भवति। यदि मोक्षः सम्प्राप्तः, मोक्षः लब्धः चेत् पुनः द्वितीयायाः इच्छायाः अवसरः एव नास्ति। अतः इच्छा कर्तव्या चेत् तादृशी एका इच्छा कर्तव्या
यस्याः इच्छायाः पूर्तिः भवति पश्चात् अन्य इच्छा न भवति, अन्या इच्छा न भवति, अन्या इच्छा इति अन्य इच्छा न भवति। तर्हि एवं प्रकारेण विविधेषु स्तरेषु चिरकालं यावदस्माकं स्थितिः नास्ति, अग्रे सरणं वर्तते, अग्रे गन्तव्यमस्ति शनैः शनैः, तदानीम् एका अवस्था आगच्छति, निराकृति अवस्था। निराकृति अवस्था प्रारम्भदशायाम् अस्माभिः सगुणचिन्तनं क्रियते, पश्चात् शनैः शनैः निर्गुणं चिन्तनं कर्तव्यम्। एकः कर्दम ऋषिः तादृशः अस्ति येन आदौ निर्गुणस्मरणं कृतं, पश्चात् मध्ये सगुणस्मृतिः, पश्चात् पुनः निर्गुणस्मृतिः। किन्तु अस्माकं तु दशा कीदृशी वर्तते, अस्माकं नाम मनुष्याणाम्, अन्येषां सामान्यजनानां कीदृशी स्थितिः? तर्हि एतस्मिन् मार्गे प्रारम्भदशायाम् एका स्थितिः भवति, सगुणदृष्टि सगुणोपासना एव प्रथमा वर्तते। काचिदेका मूर्तिः भवति, तस्याः मूर्तेः चिन्तनं कृत्वा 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 शनैः शनैः निर्गुणावस्था आगच्छति चिन्तनस्य। एकः कर्दम ऋषिः विलक्षणः अस्ति। द्वितीयः श्रीमद्भागवत महापुराणे अष्टमस्कन्धे गजेन्द्रः अस्ति। यह गजेन्द्रः भगवतः स्तुतिं करोति, तत्र सर्वत्र स्तुतौ यानि विशेषणानि सन्ति तानि सर्वाण्यपि विशेषणानि निर्गुणब्रह्मणः सन्ति, सगुणब्रह्मणः नास्ति। विशेषणानि निर्गुणब्रह्मणः एव सन्ति, सर्वाण्यपि विशेषणानि। एकवारं यदि अवसरः लभ्यते चेत् श्रीमद्भागवत महापुराणे अष्टमस्कन्धे गजेन्द्रेण कृता स्तुतिः, गजेन्द्र स्तुतिः, सा स्तुतिः पठनीया, तेन ज्ञानं भविष्यति। स गजेन्द्रः कथयति, तर्हि तस्य निर्गुणब्रह्मणः प्रतिपादनं कृतं वर्तते। तद्वत् मनुष्यस्यापि विचारेषु विक्षेपः भवति, विचारेषु विक्षेपः, किन्तु विचारं का करोति? बुद्धिः विचारयति। अर्थात बुद्धिः अपि परमं चरमं लक्ष्यं नास्ति, तस्याः बुद्धेः अपि एका मर्यादा वर्तते। अन्तिमसमये पूर्णरूपेण बुद्धिः स्वस्था न भवति। सुतीक्ष्णा सुविचक्षणा बुद्धिः न भवति, विस्मर्यते। ये वृद्धाः सन्ति, अस्माभिः वृद्धाः विलोकिताः सन्ति, भवद्भिरपि विलोकिताः स्युः, किन्तु तेषां बुद्धिः वृद्धावस्थायां सर्वेषामपि, किन्तु बुद्धिः सहकारं न यच्छति। कुत्रचित् कुत्रचित् भगवत्कृपा वर्तते चेत् अन्तिमकालेपि बुद्धिः सह एव भवति, किन्तु ततोपरि एकं तत्त्वं वर्तते, आत्मतत्त्वम् अस्ति, नान्यथा बुद्धिस्तु शिथिला भवति। तद्वत् पश्चादपि मयि किञ्चित् अवशिष्यते। मयि इन्द्रियाणि सन्ति, मयि मनः वर्तते, मयि बुद्धिः अस्ति, तर्हि एतावदेव अस्ति इति न, मम सम्पत्तिः एतावती एव अस्ति इति न। एतस्योपरि अन्यापि एका सम्पत्तिः अस्ति, सा सम्पत्तिः अस्ति आत्मनः। आत्मनः, आत्मवान्, आत्मवती, पुल्लिंगे आत्मवान्, स्त्रीलिंगे आत्मवती। किन्तु अत्र शरीरस्य बोधः पुनः भवति, देहाध्यासः भवति चेत् आत्मवान् आत्मवती एतादृशः पुनः भेदः भवति। नान्यथा अलक्ष्यलिंगो निजलाभतुष्टो वृतश्च बालैरवधूतवेषः। पुनरेकवारम् अस्माभिः श्री शुकदेवस्य स्मरणं क्रियते। भगवत्पादाः यदा सद्गुरोः स्मरणं कुर्वन्ति तस्मिन् समये ते कथयन्ति, यस्यान्तं नास्ति मध्यं नहि करचरणं नाम गोत्रं न सूत्रं नो जातिर्नैव वर्णो न भवति पुरुषो नो नपुंसं न च स्त्री नाकारं नो विकारं नहि जनि मरणं नास्ति पुण्यं न पापं नो तत्त्वं तत्त्वमेकं सहज समरसं सद्गुरुं तं नमामि। तर्हि यत्र सद्गुरोः कल्पना कीदृशी कृता वर्तते, यत्र भेदबुद्धिः नास्ति,
पूर्णतया ऐक्यभावम् अनुभवति, अनुभवं करोति, अनुभवति, तादृशः अस्ति चेत् सः सद्गुरुः वर्तते। अत्रापि तथैव उक्तं वर्तते यत् एकं विशिष्टं तादृशं चैतन्यमस्ति, शुद्धचैतन्यमस्ति, यत्र इन्द्रियाणामपि बाहुल्यं नास्ति, यत्र मनसः अपि बाहुल्यं नास्ति, यत्र बुद्ध्याः अपि बाहुल्यं नास्ति, आत्मनः बाहुल्यं वर्तते, शुद्धचैतन्यं यस्मै कथ्यते, तादृशी अपि एका स्थितिः आगच्छति। तेन चैतन्येन अस्माभिः विचारः कर्तव्यः। तेन चैतन्येन अस्माभिः उच्यते पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। तर्हि पूर्णम् एव अवशिष्यते नाम किम्? तर्हि एकः परमात्मा एव अवशिष्यते। पश्चादहं यदेतच्च योऽवशिष्येत सोऽस्म्यहम्, अन्ते यद् अवशिष्यते सः अहम् अस्मि। तत्रापि तथैव उक्तं वर्तते। चतुश्लोक्यां श्रीमद्भागवत महापुराणे तथैव उक्तं वर्तते, यः अन्ते अवशिष्यते सः अहम् अस्मि। तर्हि तत्रापि उक्तं सः अहम् अस्मि। तत्त्वमसि सदृशमेव तद्वाक्यं वर्तते। तर्हि अत्र पुनरेकवारम् उक्तं यत् बुद्ध्या भेदः न कर्तव्यः। भवतु बुद्धिः भेदं करोति, अर्थात् भेद बुद्धिः। मनसः अपि चाञ्चल्यं वर्तते, देहः अपि क्षणभङ्गुरः अस्ति। एवं प्रकारेण सर्वेषामपि काचित् मर्यादा वर्तते, किन्तु एकः एव भावः तादृशः वर्तते, तस्य अन्वयः कर्तव्यः। अत्र पुनः अन्वयव्यतिरेकाभ्यां यत् स्यात् सर्वत्र सर्वदा इति यदुक्तम् अस्ति तद्वदत्र पुनः तदनुसन्धेयं। किं? तर्हि देहस्य व्यतिरेकः कर्तव्यः, मनसः व्यतिरेकः कर्तव्यः, बुद्ध्याः व्यतिरेकः कर्तव्यः, किन्तु आत्मनः अन्वयः कर्तव्यः। आत्मनः व्यतिरेकः न कर्तव्यः। व्यतिरेकशब्दस्य एकः अर्थः भवति अभावः। इन्द्रियाणाम् अभावः, मनसः अभावः, बुद्ध्याः अभावः, प्राणानाम् अभावः, किन्तु आत्मनः अन्वयः कर्तव्यः, संयोजनं तेन सह स्थातव्यम्। अतः अत्र अन्वयः कर्तव्यः, व्यतिरेकः न कर्तव्यः। किन्तु व्यतिरेकः कस्य कर्तव्यः? तर्हि व्यतिरेकः कर्तव्यः भवति अन्तःकरणस्य, प्राणानां व्यतिरेकः, आत्मनः अन्वयः। अनेन प्रायः सर्वं स्पष्टं भविष्यति। इदं यद् कथनमस्ति, योऽयं विचारः सम्प्राप्तः, अनेन काचित् स्पष्टता भविष्यति। देहस्य व्यतिरेकः कर्तव्यः, देहाध्यासः, देहस्य व्यतिरेकः कर्तव्यः, इन्द्रियाध्यासः, इन्द्रियाणामपि व्यतिरेकः कर्तव्यः, प्राणाध्यासः, प्राणानामपि व्यतिरेकः कर्तव्यः, अंतःकरणाध्यासः, अंतःकरणस्यापि व्यतिरेकः कर्तव्यः, स्वरूपविस्मृतिः, एतस्यापि व्यतिरेकः कर्तव्यः। किन्तु आत्मनः यदि अन्वयः क्रियते चेदेव अन्तिमं सोपानं सार्थकं भवति, तत्पूर्वं न भविष्यति इति अत्र कथनस्य तात्पर्यं वर्तते। तर्हि यावत् कालपर्यन्तम् अहम् अन्तः अस्मि, अहं बहिः अस्मि, अहं सर्वत्र अस्मि इति स्वयम् एकः ईश्वरः एव वक्तुं शक्नोति। अस्माकं सामर्थ्यं तादृशं नास्ति। अहम् अन्तः अस्मि, अहं बहिः अस्मि इति वस्तुसन्दर्भे वक्तुं शक्यते। यदहं गृहस्य अन्ते अन्तः अस्मि, अहं गृहात् बहिः अस्मि, किन्तु परमात्मा तथा न वदति। अहं जगति अपि अस्मि, तव पिण्डे अपि अस्मि, अहं ब्रह्माण्डे अपि अस्मि इति कृत्वा ईश्वरस्य एकं नाम वर्तते अन्तर्यामी। अन्तर्यामी, अंतःकरणस्य नियमनं यमनं करोति इति अन्तर्यामी। शुद्धभावः प्रभौ स्थाप्यो न चातुर्यं प्रयोजकम्
अंतर्यामी समस्तानां भावं जानाति मानसम्। तर्हि ईश्वरः अस्ति तादृशः, सः अन्तः अपि अस्ति बहिरपि अस्ति। आभ्यन्तरजगति वर्तते तस्य सत्ता, बाह्यजगति अपि वर्तते तस्य सत्ता। अस्माकं स्थितिः तादृशी नास्ति। एकस्मिन्नपि स्थाने अस्माकं सत्ता नास्ति, बाह्यजगति अपि अस्माकं सत्ता नास्ति। अस्माकं सत्ता अस्ति एतादृशम् अस्माभिः अनुभूयते, किन्तु सः भ्रमः अस्ति। कुत्रापि अस्माकं सत्ता नास्ति। कारणं यत्र यत्र यस्मिन् यस्मिन् पदार्थे अस्माभिः सत्ता क्रियते, यदा एतस्य देहस्य मृत्युः भवति, पश्चात् तेषु पदार्थेषु कस्यचित् अन्यस्य सत्ता भवति। इदानीं यदि अहं कथयामि इदं गृहं मम नाम्ना अस्ति, अत्र एतस्मिन् गृहे मम सत्ता अस्ति, किन्तु एतत् शरीरं नष्टं भवति चेत् सा सत्ता चिरं न तिष्ठति, पश्चात् सत्ता परिवर्तनं भवति। किन्तु ईश्वरः कथयति यस्मिन् जगति मम सत्ता वर्तते तस्मिन् जगति सदा सर्वदा मम सत्ता अस्ति। भूतकालेपि मम सत्ता आसीत्, वर्तमानेपि सत्ता अस्ति, भविष्यत्कालेपि ममैव सत्ता भविष्यति। इदानीं कोऽपि न कथयति यत् अयं समुद्रः मम अस्ति, ईश्वरः कथयति सरसामस्मि सागरः, तस्य सत्ता वर्तते। कश्चिदपि मनुष्यः तथा वक्तुं न शक्नोति यद् एतस्मिन् पर्वते मम सत्ता अस्ति। परमात्मा कथयति, स्पष्टरूपेण न कथयति, तथापि अस्माभिः तस्य सत्तायाः स्वीकारः कर्तव्यः भवति। अस्माकम् आवागमनम् अस्ति, स तु चिरं तिष्ठति। एवं प्रकारेण अत्र बहु उत्तमः अयं विषयः प्रस्थापितः वर्तते भगवत्पादैः। अतः श्रुतयः कथयन्ति किं कथयन्ति? आत्मनः चिन्तनं कर्तव्यम्, आत्ममन्थनं कर्तव्यं। कारणं तत्र तेन भावेन ऐक्यं वर्तते। शरीरदृष्ट्या अहम् ईश्वरसदृशः अस्मि इति न, मनसः दृष्ट्या अहम् ईश्वरेण सदृशः वा ईश्वरसदृशः अस्मि इति न, प्राणैः अहम् ईश्वरसदृशः अस्मि इति न, किन्तु आत्मना वा आत्मा मम तादृश एव अस्ति यादृशः ईश्वरस्य अस्ति। तर्हि पुनः अत्र एकवारम् एतद् प्रष्टव्यं भवति, आत्मा अर्थात् किं, परमात्मा अर्थात् किम्। तर्हि व्यष्टिविचारं करोति सः आत्मा, समष्टिविचारं करोति इति परमात्मा। सामान्यः अयं बोधः प्राप्तव्यः। अनेन स्पष्टता भवति। का स्पष्टता भवति? इयमेव स्पष्टता भवति यद् आवयोर्द्वयोर्मध्ये इदमेव एकं तात्पर्यं कथनमस्ति। तर्हि इदं ब्रह्मतत्त्वम् एव सत्यं वर्तते, एतस्माद् अपरं किञ्चित् मनःशुद्ध्यै न विद्यते। इदमेव कथनमस्ति। कालस्य अनुसन्धानं न जातं, क्षन्तव्योऽयं जनः। द्वाभ्यां श्लोकाभ्यां सत्रमिदमस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांतिः शांतिः शांतिः। ओम।